हरिः ॐ मा स्वस्ति नः इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। बृहदश्वा मरुतः पृश्निमातरः शुभं जावानो विदथे कुजग्मयाग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यशेदेवहितं यदायुः। शतमिन्नु शरदो अन्ति देवा यत्रा न शक्रा जरसं नूनं मा पुत्रासो यतर्पितरो भवन्ति मा नो मद्यारीरिषतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं तं पत्नीमृणुं गच्छेम देवाः पुत्रैर्भ्रातृभिरुत वा हिरण्यैः नाकं गृभ्णानः सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवा आयुष्यं वर्चस्वगुं रायस्पोषमुद्भिदं मा इदगुं हिरण्यं वर्चस्वजेत्राय विशधातुमं मा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ॐ यतो यथा समीहसे ततो नो अभयं कुरु शं नः कुरु प्रजाभ्यो नः पशुभ्यः सुखशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु।